अनिर्वाच्या विद्याद्वितय सचिवस्य प्रभवतो विवर्तायस्यैते वियदनिलतेजो भवनयः यतश्चाभूद् विश्वं चरमचरमुच्चावचमिदं नमामस्तद्ब्रह्मा परिमितसुखज्ञानममृतम्। अथातो ब्रह्मजिज्ञासा इत्यत्र अथ शब्दस्य आनन्तर्यम् इत्यर्थः। साधनचतुष्टयसम्पत्त्यनन्तरं ब्रह्मजिज्ञासा भवति इति वाक्यार्थः एतावत्पर्यन्तम् अस्माभिः अवलोकितः। गतकक्ष्यायाम् अतः इति द्वितीयस्य पदस्य कः अर्थः इति चिन्तनं समारब्धम् आसीत्। तद्विषये किञ्चिदिव निरूप्य अद्यतनं विषयं प्रविशामः। अतः शब्दस्य हेत्वर्थकत्वम् इति प्रतिज्ञा वर्तते। अतः शब्दः हेत्वर्थकः इति उक्तम्। भगवत्पादैः तत्र व्याख्यानं कृतम् अस्ति। यस्मात् वेद एव अग्निहोत्रादीनां श्रेयस्साधनानां अनित्यफलतां दर्शयति तद्यथेह कर्मचितो लोकः क्षीयते एवमेव अमुत्र पुण्यचितो लोकः क्षीयते इत्यादिः तथा ब्रह्मविज्ञानादपि परं पुरुषार्थं दर्शयति ब्रह्मविदाप्नोति परं इत्यादिः। तस्मात् इति एतावत्पर्यन्तं भाष्यकारैः अतःशब्दस्य अर्थः उक्तः अस्ति। कथमयमर्थः प्राप्यते? किमर्थं वा एतादृशः अर्थः भगवत्पादैः निरूपितः इति बोधयितुं काञ्चित् शङ्काम् उत्थाप्य तस्याः शङ्कायाः समाधिं वक्तुं समाधानार्थम् एतादृशः ग्रन्थः प्रणीतः भगवत्पादैः इति भामतीकाराणां व्याख्यानमस्ति। तत्र एतादृशः प्रश्नः वर्तते, एतादृशः आक्षेपः वर्तते यद् भवता उक्तं साधनचतुष्टय सम्पत्त्यनन्तरं ब्रह्मजिज्ञासा भवति इति। तत् तिष्ठतु नाम साधनचतुष्टये द्वितीयं यत् साधनं वर्तते वैराग्यरूपं तदेव प्रथमतः न भवति इति अत्र प्रश्नः क्रियते। फलात् वैराग्यम् अपेक्षितं किल? तत्र पूर्वपक्षिणां मनसि किं वर्तते इत्युक्ते किन्नाम फलम् इति तैः किञ्चित् चिन्तनं क्रियते। अनुकूलवेदनीयं फलम् इति उच्यते। यः इच्छायाः विषयः सः फलम्। तर्हि यत्र इच्छाविषयत्वं वर्तते ततः वैराग्यं न सम्भवति किल इति प्रश्नकर्तुः आशयः। तदुपरि केनचिदुक्तं यद्यपि सुखम् इष्यते, ऐहिकं वा आमुष्मिकं वा सुखं यद्यपि इष्यते तथापि तत्र दुःखसम्पर्कः वर्तते किल, दुःखानुषङ्गः तत्र दृश्यते, दुःखसम्बन्धः दृश्यते, अतः तादृशात् सुखात् वैराग्यं भवितुम् अर्हति इति कश्चित् मध्ये अवान्तरशङ्कां करोति। इत्युक्ते सुखस्य अनुकूलवेदनीयत्वात्, सुखस्य इच्छा विषयत्वात् सुखात् वैराग्यं न भवति इति पूर्वपक्षः। तदुपरि केनचित् प्रश्नः क्रियते सुखं केवलं नैव उपलभ्यते, दुःखानुषङ्गः तत्र वर्तते एव, तर्हि दुःखानुषङ्गदर्शनात् सुखेऽपि वैराग्यं भवितुम् अर्हति इति यदि कश्चित् ब्रवीति तस्य उत्तरं पूर्वपक्षिणा उच्यते तर्हि दुःखेऽपि सुखानुषङ्गः दृश्यते, सुखसम्बन्धः वर्तते, तर्हि दुःखेऽपि अनुरागः कुतो न जायते? किञ्चित् दुःखम् अस्ति इत्येतावता किं सुखं परित्यक्तुं शक्यते इति आशयः पूर्वपक्षिणा। किञ्चित् दुःखम् अवश्यं भवति, तावता किं सुखे वैराग्यं भवेद्वा? न भवेत् इति नीतिः। दुःखपरिहारार्थं यतनीयं, दुःखानुषङ्गः अस्ति इति कृत्वा सुखं न परित्यक्तव्यं, किन्तु दुःखं परिहृत्य सुखमात्रम् उपभोक्तव्यम् इति नीतिः वर्तते इति बोधितं कैश्चित् उदाहरणैः। तत्र उदाहरणम् एतादृशम् आसीत्, मत्स्यार्थी सशल्कान् सकण्टकान् मत्स्यान् उपादत्ते, स यावदादेयं तावदादाय निवर्तते
यथावा धान्यार्थी सपलालानि धान्यानि आहरति यावदादेयम् तावत् स्वीकरोति अन्यत् सर्वं परित्यजति तद्वदेव भवतापि कर्तव्यम् दुःखानुषङ्गः सुखे अस्ति इति कृत्वा सुखं सुखाद् वैराग्यं सुखे वैराग्यं मास्तु किन्तु दुःखपरिहारार्थं यत्नः विधीयताम् इति किञ्चिदुक्तं तदुपरि एकं सोपानमितोऽप्यग्रे उक्तं कथञ्चित् ऐहिकं सुखं परित्यक्तुं शक्येतापि किन्तु आमुष्मिकं स्वर्गाख्यं यत् सुखं वर्तते तत्तु अवश्यं न परित्यक्तव्यम् अवश्यं ततः वैराग्यं न जायते कुतः इत्युक्ते आमुष्मिकं सुखं कीदृशम् अस्ति तत्र काः श्रुतयः सन्ति इत्युक्ते एतादृश्यः श्रुतयः उदाहृताः अपाम सोमम् अमृता अधूम सोमं पीत्वा अमृतत्वम् अस्माभिः प्राप्तम् अक्षय्यं हवै चातुर्मास्य याजिनः सुकृतं भवति यः चातुर्मास्यं करोति तस्य यत् सुकृतं तत् अक्षय्यं भवति तस्य सुखस्य नाशो नास्ति तर्हि आमुष्मिकं सुखम् अविनाशि इति प्रतीयते प्रतीयते तर्हि तादृशे सुखे कथं वा वैराग्यं भवितुम् अर्हति अतः किम् इत्युक्ते दुःखानुषङ्गदर्शनात् ऐहिकं सुखं कथञ्चित् परित्यक्तुं शक्येतापि आमुष्मिकं तु नैव परित्यक्तव्यं तस्य नित्यत्वात् इति एतावत्पर्यन्तं गते पाठे अस्माभिः चिन्तितमासीत् ततः अग्रिमभागः अद्य द्रष्टव्यः अस्ति अन्तिमां पङ्क्तिं पठित्वा अग्रिमं भागं पश्यामः अपि च दृष्टं सुखं चन्दनवनितादिसङ्गजन्म क्षयितालक्षणेन दुःखेन आघ्रातत्वात् अतिभीरुणा त्यज्येतापि न तु आमुष्मिकं स्वर्गादि तस्य अविनाशित्वात् श्रूयते हि अपामसोमम् अमृता अभूम इति तथा च अक्षय्यं हवै चातुर्मास्ययाजिनः सुकृतं भवति इति एतावत्पर्यन्तम् अस्माभिः दृष्टमासीत् एतदुपरि एका शङ्का अस्ति समीचीना शङ्का अस्ति वेदान्तपरिभाषायाः आदौ एव एतादृशी शङ्का तत्रापि कृता अस्ति परिभाषाग्रन्थेऽपि अस्ति मोक्षस्य परमपुरुषार्थत्वनिरूपणार्थमपि समानः सन्दर्भः आसीत् अतः किञ्चित् श्रद्धया शृण्वन्तु एतदुपरि का शङ्का इत्युक्ते आमुष्मिकं सुखम् अविनाशि इति त्वया प्रतिपाद्यते किन्तु एका व्याप्तिः वर्तते खलु यत् कृतकं तत् अनित्यं यत् कृतकम् इत्युक्ते यस्य उत्पत्तिः वर्तते यस्य जन्म वर्तते यत् जायते तस्य नाशोऽपि वर्तते तत् अनित्यम् इति व्याप्तिः वर्तते किल इदानीं भवता उक्तम् आमुष्मिकं सुखम् अविनाशि इति अहं तत्र पृच्छामि आमुष्मिकस्य सुखस्य जन्यत्वमस्ति न वा जन्यत्वम् अस्ति तर्हि जन्यत्वेन हेतुना तस्य नाशोऽपि भवति इति मया अनुमातुं शक्यते आमुष्मिकं स्वर्गाख्यं सुखं विनाशि कृतकत्वात् घटवत् इति मया अनुमानं कर्तुं शक्यते तर्हि अनेन अनुमानेन आमुष्मिकस्य सुखस्यापि विनाशो भवति क्षयितालक्षणेन दुःखेन तदपि आघ्रातं वर्तते दुःखानुषङ्गः तत्रापि दृश्यते इति अनुमानेन मया ज्ञातुं शक्यते खलु इति एका शङ्का तस्या शङ्कायाः समाधानम् उच्यते पूर्वपक्षिणा आमुष्मिकस्य सुखस्य कृतकत्वेन हेतुना अनित्यत्वं भवता अनुमातुं न शक्यते कुतः भवता कीदृशम् अनुमानमुक्तम् आमुष्मिकं सुखं विनाशि कृतकत्वात् घटवत् इति त्वया अनुमानम् उक्तम् अहम् अस्मिन् अनुमाने दोषं प्रदर्शयामि अत्र यः हेतुः वर्तते सः वस्तुतः हेतुः न किन्तु हेत्वाभासः वर्तते हेतुवदाभासते न हेतुत्वं तत्र वर्तते कः दोषः अस्ति अत्र इत्युक्ते बाधः इति दोषः वर्तते प्रमाणान्तरेण साध्यस्य अभावः अत्र निश्चेतुं शक्यते प्रमाणान्तरेण साध्यस्य अभावः निश्चेतुं शक्यते चेत् सः हेतुः बाधितः इत्युच्यते साध्याभाववत् पक्षो बाधः इति तदीयं लक्षणं तार्किकाः वदन्ति
प्रकृते केन प्रमाणान्तरेण अस्य अवमानस्य बाधो भवति इत्युक्ते आगमेन भवति। इदानीम् अस्माभिः आगमः प्रदर्शितः किल अक्षय्यं भवै चातुर्मास्य याजनः सुकृतं भवति इति अस्माभिः आगमः प्रदर्शितः। तर्हि आगमेन अनुमानमिदं बाधितं वर्तते, अतः कृतकत्वेन अनित्यत्वम् अनुमातुं न शक्यते। तदर्थम् एकम् उदाहरणं वर्तते, यद्यपि अन्येषु ग्रन्थेषु प्रसिद्धम् उदाहरणमेव तथापि यत्र तत् केवलं सूचितम् अस्ति अतः तस्य अर्थं वदामि। आगमेन अनुमानस्य बाधो भवति इति बोधयितुम् एकं प्रसिद्धं शास्त्रीयम् उदाहरणम्। तादृशम् एकम् अनुमानं वदामि यस्य अनुमानस्य आगमेन बाधा अस्ति। कीदृशम् अनुमानम् इत्युक्ते भामतीकारैः लिख्यते नरशिरः कपालशौचानुमानम् इति। नरशिरः कपालं शुचि प्राण्यङ्गत्वात् शङ्खवत् इति अनुमानं वर्तते। नरशिरः कपालम् इत्युक्ते आङ्ग्लभाषायां स्कल् इति वदन्ति खलु, तदेव अत्र विवक्षितम् अस्ति, अस्थिविशेषः। नरशिरः कपालम् अयं पक्षः, अस्मिन् नरशिरः कपाले शुचित्वं शुद्धत्वं पवित्रत्वं साधयितुं कश्चिदिच्छति। तदर्थं हेतुप्रयोगः तेन कृतः प्राण्यङ्गत्वात् इति। यत्र यत्र प्राण्यङ्गत्वं तत्र तत्र शुचित्वम् इति इयं व्याप्तिः अनुमानकर्तुः मनसि वर्तते। भोः इयं व्याप्तिः तेन कुत्र गृहीता? प्राण्यङ्गं चेत् शुचित् भवति वा तत् इत्युक्ते शङ्खे तादृशी व्याप्तिः गृहीता वर्तते। शङ्खः शुद्धः पवित्रः, कर्मकाण्डेषु वैदिककर्मसु बहुत्र शङ्खस्य उपयोगः अस्ति, तर्हि तस्य शुचित्वम् अस्ति शुद्धत्वम् अस्ति, किञ्च प्राण्यङ्गत्वमपि तत्र अस्ति। तर्हि यत्र यत्र प्राण्यङ्गत्वं तत्र तत्र शुचित्वं यथा शङ्खे, तर्हि शङ्खे तेन व्याप्तिः गृहीता अस्ति। तर्हि प्राण्यङ्गत्वेन हेतुना नरशिरः कपालस्यापि शुचित्वं साधयितुं कश्चिदिच्छति, किन्तु इदम् अनुमानमपि आगमेन बाधितं वर्तते। अहम् इदमेव उक्तवान्, अनुमानस्य आगमेन बाधो भवति इति वक्तुम् एकः दृष्टान्तः अपेक्षितः। तद्दृष्टान्तेन दार्ष्टान्तिकेऽपि तथैव, यद्यपि कृतकत्वेन अनित्यत्वं त्वया अनुमीयते किन्तु अनुमानस्य आगमेन बाधो भवति इति ज्ञातव्यम्। प्रकृते कः आगमः? प्रकृते इत्युक्ते दृष्टान्ते नरशिरः कपालं शुचि प्राण्यङ्गत्वात् शङ्खवत् इति अनुमानम् आगमबाधितम्, आगमम् आगमेन बाधः वर्तते अस्य अनुमानस्य। कः आगमः इत्युक्ते नारं स्पृष्ट्वा अस्थि सस्नेहं सवासा जलमाविशेत् इति किञ्चित् विधानं वर्तते। नारम् अस्थि स्पृष्ट्वा, नारम् इत्युक्ते नरस्य अस्थि, स्पृष्ट्वा सवासाः जलमाविशेत् इति प्रायश्चित्तं विहितम् इत्युक्ते यत् वस्त्रं धृतम् अस्ति तेन वस्त्रेण सह जले निमज्जनं कर्तव्यं, सवासाः जलमाविशेत्। अनेन किम् अवगम्यते? नर अस्थिस्पर्शनम् अशुद्धिकरं, तर्हि शुद्ध्यर्थं किञ्चित् प्रायश्चित्तं विहितं वर्तते। तर्हि एतादृशेन आगमेन अनुमानस्य बाधो भवति, यथा तद्वत् प्रकृतेऽपि कृतकत्वेन अनित्यत्वानुमानं यत् आसीत् तव तस्य आगमेन बाधो भवति। अतः आगमेन उक्तं किल, अतः जन्यम् अपि आमुष्मिकं सुखं क्षयितालक्षणेन दुःखेन आघातं नास्ति इति अभिप्रायेण अग्रिमा गूढार्था पङ्क्तिः वर्तते, पश्यन्तु। न च कृतकत्वहेतुकं विनाशित्वानुमानम् अत्र भवति सम्भवति। नरशिरः कपाल शौचानुमानवत् आगमबाधित विषयत्वात् महानर्थः व्याख्यातः वर्तते, सम्यक् ज्ञातव्यम्। कृतकत्वहेतुकं विनाशित्वानुमानम् अत्र न सम्भवति, कुतः? आगमेन बाधः वर्तते इति कृत्वा। तत्र उदाहरणं किम्? नरशिरः कपाल शौचानुमानं यथा आगमबाधितं तद्वत् इति। तथा च किं जातम् इत्युक्ते अन्ततो गत्वा ऐहिकं सुखं धीरुणा त्यज्येत चेदपि आमुष्मिके सुखे तु अवश्यं वैराग्यं न भवति, तर्हि साधनचतुष्टय सम्पत्तिः न भवति इति कृत्वा ब्रह्मजिज्ञासा न भवति इति पूर्वपक्षिणां तत्र आशयः अस्ति। पूर्वपक्षः अत्रैव उपसंहर्तव्यः, अनन्तरं सिद्धान्तभागः अस्माभिः ज्ञातव्यः वर्तते, पश्यन्तु। तत्तस्मात् यथोक्तसाधनसम्पत्त्यभावात्
न ब्रह्म जिज्ञासा इति प्राप्तम् इति पूर्वपक्षः प्राप्तः वर्तते। एवं प्राप्ते आह भगवान् सूत्रकारः अतः इति अस्य प्रश्नस्य उत्तरं वक्तुमेव सूत्रकारेण भगवता बादरायणेन अतः इति हेत्वर्थकं पदं तत्र निक्षिप्तं वर्तते। तस्य अर्थं याचष्टे भाष्यकारः यस्मात् वेद एव इति पश्यन्तु अयम् अभिसन्धि तात्पर्यम् आचार्यैः वर्ण्यते। तत्र किमस्ति इत्युक्ते तेन यत् उदाहरणमुक्तमस्ति तेन यः दृष्टान्तः उक्तः सः विषमः वर्तते। तेन किमुक्तमासीत् इत्युक्ते नहि भिक्षुकाः सन्ति इति स्थाल्यो नाधिश्रीयन्ते नहि मृगाः सन्ति इति शालयो नोप्यन्ते इति तेन उक्तमासीत्। प्रायः मया किञ्चित् अन्यथा उक्तं नहि मृगाः सन्ति इति शालयो नोप्यन्ते भिक्षुकाः सन्ति इति स्थाल्यः नाधिश्रीयन्ते। कः अर्थः आसीत्? भोः मृगाः सन्ति इति कृत्वा कृषिबलेन किं कृषिरपि न कर्तव्या वा? तेन अवश्यं कृषिः कर्तव्या, किन्तु मृगाणां परिहारे यत्नोऽपि कर्तव्यः, अवश्यं तस्य तादृशात् कर्मणः वैराग्यं न भवेत्। एवमेव भिक्षुकाः सन्ति इति आगत्य पृच्छन्ति इति कृत्वा किं पाकः न कर्तव्यो वा? तथा न, भिक्षुकाणां परिहारे यत्नः कर्तव्यः, पाकस्तु अवश्यं कर्तव्यः, वैराग्यं तस्मान्न भवति इति तेन उदाहरणरूपेण उक्तमासीत्। किन्तु विषमो दृष्टान्तः अस्ति अयम्, यतोहि किञ्चित् दुःखं महता यत्नेन परिहर्तुं शक्येत, किन्तु तादृशम् अपि दुःखं वर्तते यत् अवर्जनीयम्। अवर्जनीयतया दुःखम् आगतं चेत् किं कुर्मः वयम्? दुःखसङ्गः सर्वथा वारयितुं नैव शक्यते। पश्यन्तु तदेव आदौ वदन्ति, किं वदन्ति? सत्यं मृगभिक्षुकादयः शक्याः परिहर्तुं पाचककृषीवलादिभिः, पाचकेन भिक्षुकाः परिहर्तुं शक्याः, कृषिवलेन मृगाः परिहर्तुं शक्याः, किन्तु सर्वथा अत्र परित्यक्तुं शक्यते चेदपि सर्वत्रापि दुःखस्य परिहारः कर्तुं शक्यते वा? अवश्यं किञ्चित् अवर्जनीयं दुःखम् अस्त्येव इति वदन्ति। दुःखं तु अनेकविध अनेककारणसम्पातजम् अशक्यपरिहारम्। दुःखं कीदृशं वर्तते? अशक्यपरिहारमपि किञ्चित् दुःखं लभ्यते। अशक्यपरिहारमित्युक्ते अशक्यः परिहारः यस्य दुःखस्य, तद्दुःखम् अशक्यपरिहारम्। तत्र एकम् उदाहरणं वदन्ति, अन्ततः साधनपारतन्त्र्य क्षयितालक्षणयोः दुःखयोः समस्तकृतकसुख अविनाभावनियमात्। भोः यत् यत् जन्यं सुखम् अस्ति तत्सर्वं क्षयितालक्षणेन दुःखेन संयुक्तमेव वर्तते। यत् यत् जन्यं सुखं वर्तते तत्सर्वम् अपि साधनपारतन्त्र्यरूपदुःखेन आघ्रातमेव वर्तते। अन्ततो गत्वा इदं द्वयम् अवश्यं भवति। भोः जन्यं सुखं चेत् तत्र साधनपारतन्त्र्यं वर्तते एव, महता प्रयासेन साधनानां व्यापारं कृत्वा एव कर्त्रा तत्र सुखम् उपभुज्यते इति स्थितिः। एवमेव जन्यत्वादेव तस्य सुखस्य क्षयिष्णुत्वं वर्तते, क्षयो भविष्यत्येव। अतः अन्ततः किञ्चित् दुःखं परिहर्तुं शक्येतापि, किन्तु क्षयितालक्षणं दुःखं, साधनपारतन्त्र्यलक्षणं दुःखम् अवर्जनीयं, नान्तरीयकं तत्तु भवत्येव इति वर्तते। पश्यन्तु तत्र एकम् उदाहरणम्, न हि मधुविषसम्पृक्तमन्नं विषं परित्यज्य स मधु शक्यं शिल्पिवरेणापि भोक्तुं। विषसम्पृक्तमन्नं वर्तते, मधुविषसम्पृक्तमन्नं वर्तते इत्युक्ते कस्मिंश्चित् अन्ने मधु अपि स्थापितं, विषम् अपि स्थापितम्। इदानीं कश्चित् अतिनिपुणः, अत्यन्तं कुशलोऽपि जीवः, मानवः, मनुष्यः तत्र विषं परित्यज्य समधु अन्नं भोक्तुं शक्नोति वा? नैव शक्यते। इत्युक्ते तादृशस्थले दुःखम् अवश्यं वारयितुं न शक्यते। तदर्थमिदम् उदाहरणं, क्षयितालक्षणं दुःखं साधनपारतन्त्र्यलक्षणदुःखं च अवर्जनीयं, तत्तदर्थमेकम् उदाहरणं। शिल्पिवरेणापि अत्यन्तकुशलेनापि अत्यन्तनिपुणेनापि नरेण विषं परित्यज्य समधु अन्नं भोक्तुं शक्यते वा? नैव शक्यते इति अत्र उच्यते।
हाँ भोः तेन उक्तम आसीत् क्षयितालक्षणं दुःखम् आमुष्मिके सुखे नास्ति, आमुष्मिकं सुखं तु नित्यं वर्तते, तदर्थम् आगमः अपि अस्माभिः उदाहृतः वर्तते। अपाम सोमम् अमृता अभूम अक्षय्यं हवै चातुर्मास्य याजनः सुकृतं भवति। तर्हि आगमेन किम् अवगतम्? आमुष्मिकं सुखं नित्यं वर्तते, अविनाशि वर्तते, क्षयितालक्षणं दुःखं तत्र नास्ति इति खलु अवगतं। भवता कथम् उच्यते यत्किञ्चित् जन्यं सुखं चेत् तत्र क्षयो भविष्यत्येव? कथं वक्तुं शक्यते? आगमबाधितं तव अनुमानमिति मया प्रतिपादितं खलु इति एका जिज्ञासा। तत्र उच्यते पश्यन्तु, श्रुतिद्वयं वर्तते भोः, अपाम सोमम् अमृता अभूम इत्यपि श्रुतिः वर्तते। तद्यथेह कर्मचितो लोकः क्षीयते एवमेव पुण्यचितो लोकः क्षीयते इत्यपि श्रुतिः वर्तते। इदानीम् एकया श्रुत्या किम् उच्यते? आमुष्मिकं सुखम् अविनाशी इति उच्यते। अपरया श्रुत्या किम् उच्यते? पुण्यचितः लोकः अपि क्षीयते इति उच्यते, इत्युक्ते स्वर्गाख्यं सुखम् अपि नश्यति इति श्रुतेरर्थः। इदानीं द्वयोः श्रुतित्वं वर्तते, श्रुतित्व अविशेषाद्वयोः प्रामाण्यं वक्तव्यं। तर्हि किं स्वीकुर्मः? श्रुत्या परस्परं विरुद्धः अर्थः प्रतिपाद्यते, तर्हि तादृशस्थले मीमांसकैः एकः मार्गः आश्रितः वर्तते, तर्कसहकृतश्रुतिः प्रबला, न्यायोपबृंहितश्रुतिः न्यायरहितश्रुत्यपेक्षया बलवती भविष्यति। अतः किं कुर्मः इत्युक्ते, न्यायः कः, तर्कः कः? यत् कृतकं तदनित्यम् इति एकः न्यायः, एका व्याप्तिः, एकः नियमः सिद्धः वर्तते लोके। अयं तर्कः कस्य सहकारी भवति, कस्याः श्रुतेः सहकारी कारणं भवति इत्युक्ते, तद्यथेह कर्मचितो लोकः क्षीयते एवमेव अमुत्र पुण्यचितो लोकः क्षीयते इति श्रुतेः अनुग्रहं करोति। तर्हि इयं या श्रुतिः, सा श्रुतिः न्यायोपबृंहिता तर्कसहकृता वर्तते। तर्हि एतादृशी या श्रुतिः तर्केण उपकृता या श्रुतिः, सा तर्करहितश्रुत्यपेक्षया बलवती भविष्यति। अतः अपाम सोमम् अमृता अभूम इति श्रुतेः यथाश्रुतार्थः न स्वीकर्तव्यः, किन्तु लक्षणां स्वीकृत्य वा गौणीं स्वीकृत्य वा जघन्यवृत्तिं काञ्चित् आश्रित्य तस्याः श्रुतेः अर्थसङ्कोचः कर्तव्यः इति उपदिशन्ति भामतीकाराः। अर्थसङ्कोचः कर्तव्यः इत्युक्ते, अपाम सोमम् अमृताः अभूम, अमृतत्वं प्राप्यते इति खलु उक्तम्? तर्हि तत्र इदमुच्यते, अमृतत्वं नाम किम्? आपेक्षिकम् अमृतत्वं प्राप्यते, प्रलयपर्यन्तं तस्य नाशो न भवति इति एतावानेव अर्थः स्वीकर्तुं शक्यते। तदर्थं विष्णुपुराणवचनम् अपि अस्ति, आभूतसम्प्लवं स्थानम् अमृतत्वं हि भाष्यते। भूतसम्प्लवः इत्युक्ते सम्प्लवः प्रलयः, भूतप्रलयपर्यन्तम् आभूतसम्प्लवं स्थानम् अवस्थितिः अमृतत्वम् इति भाष्यते। तर्हि चातुर्मास्य याजिनः सुकृतम् अक्षय्यं भवति इत्युक्ते प्रलयपर्यन्तं स्थायि भवति इति एतावानेव अर्थः। किमर्थं? न्यायोपगृंहितश्रुतिः प्रबला वर्तते। सा का श्रुतिः? यत्कृतकं तदनित्यम् इति न्यायेन उपकृता श्रुतिः, पुण्यचितो लोकः क्षीयते इति श्रुतिः, सा प्रबला भवति। तर्हि आमुष्मिकम् अपि सुखं क्षयितालक्षणेन दुःखेन आघ्रातं वर्तते, साधनपारतन्त्र्यलक्षणदुःखेनापि आघ्रातं वर्तते। तर्हि दुःखानुषङ्गो वर्तते, अवर्जनीयम् इदं दुःखम्। अतः किं कुर्मः? वैराग्यं भवेत् तादृशसुखे। किञ्च यदि अन्यत् नित्यं सुखं न अभविष्यत्, तर्हि कथञ्चित् अस्तु नाम क्षयितालक्षणं दुःखं, तथापि अनित्यं सुखम् इष्येत। कदा? यदि तु नित्यं सुखम् अन्यत् न स्यात्, किन्तु नित्यं सुखं किञ्चिदस्ति, तत् प्राप्तुम् उपायोऽपि अस्ति इति ज्ञात्वा अपि अनित्ये सुखे वैराग्यं न भवति वा? अवश्यं वैराग्यं भवितुम् अर्हति इति अतः इति पदस्य अर्थः अस्ति। इदानीं पङ्क्तिं पठित्वा अर्थं पश्यामः। अयमभिसन्धिः, अयमभिप्रायः, इदं तात्पर्यं, किं तात्पर्यं? सत्यम् अर्धाङ्गीकारे सत्यपदम्। सत्यं मृगभिक्षुकादयः शक्याः परिहर्तुं पाचककृषीवलादिभिः व्युत्क्रमेण अन्वयः, इत्युक्ते मृगः पाचकेन परिहर्तुं शक्यते इति न, कृषिवलेन मृगः परिहर्तुं शक्यते, पाचकेन भिक्षुकः परिहर्तुं शक्यते इति स्थितिः। दुःखं तु अनेकविध अनेककारणसम्पातजं, कारणसमूहेन जायते, अनेकविधानि कारणानि तत्र भवन्ति।
दुःखं तु अनेकविध अनेककारण संपातजं अशक्य परिहारं अन्ततः अन्ततो गत्वा साधनपारतन्त्र्य क्षयितालक्षणयोर् दुःखयोः समस्त कृतक सुख अविनाभावनीयमात् यत् यत् कृतकं सुखं वर्तते तत् सर्वं क्षयितालक्षणेन दुःखेन साधनपारतन्त्र्य लक्षणेन दुःखेन आघ्रातं वर्तते एव तयोः अविनाभावः वर्तते कृतकं सुखं चेत् तदनित्यं भवत्येव इत्यर्थः नहि मधु विषसंपृक्तम् अन्नं विषं परित्यज्य समधु शक्यं शिल्पिवरेणापि भोक्तुं क्षयितानुमानो इदं तस्य परिहारः इत्युक्ते भोः तत्र आगमबाधितम् अनुमानम् इत्युक्तं किल तस्य परिहारार्थम् अग्रिमा पङ्क्तिः क्षयितानुमानोप अनुमान उपोद्बलितं च तद्यथेह कर्मचितः इत्यादि वचनं क्षयिताप्रतिपादकम् अपामसोमं इत्यादिकं वचनं मुख्य असंभवे जघन्यवृत्तिताम् आपादयति प्रबलाश्रुतिः दुर्बलश्रुतिं दुर्बलश्रुतेः मुख्यार्थो न संभवति इति कृत्वा तां श्रुतिं जघन्यवृत्तिताम् आपादयति इति अन्वयः जघन्यवृत्तिः इत्युक्ते लक्षणा वा गौणी वा तां वृत्तिं स्वीकृत्य अर्थः वक्तव्यः शक्यार्थः स्वीकर्तुं न शक्यते इति वदन्ति यथाहुः पौराणिका विष्णुपुराणवचनम् आभूतसम्प्लवं स्थानम् अमृतत्वं हि भाष्यते किन्नाम एतादृशस्थले इत्युक्ते वैदिककर्मणा जन्यं यत् सुखं वर्तते स्वर्गाक्षं सुखं तत् कीदृशं तद् अमृतत्वं कीदृशम् आभूतसम्प्लवं स्थानं तस्य अमृतत्वस्य अवस्थितिः प्रलयपर्यन्तमेव वर्तते आभूतसम्प्लवं स्थानम् अमृतत्वं हि भाष्यते इति इति एतावत्पर्यन्तम् एकः विचारः जातः अग्रे पंक्तिः का अस्ति अत्र च ब्रह्मपदेन तत्प्रमाणं वेदः उपस्थापितः इति वर्तते अत्र संगतिः सम्यक् स्मर्तव्या अतः इति पदस्य अर्थः भगवत्पादैः उक्तः अस्ति यस्मात् वेद एव अग्निहोत्रादीनाम् इति भगवत्पादैः अतः इति पदस्य अर्थः उक्तः तत्र भास्करः इति कश्चित् ब्रह्मसूत्रभाष्यकारः अस्ति यः शङ्कराचार्याणाम् अपेक्षया अर्वाचीनः किन्तु भामतीकाराणाम् अपेक्षया प्राचीनः तेन किमुक्तम् इत्युक्ते भगवत्पादैर्यदुक्तं तद्दुष्टं वेदस्य परामर्शः अत्र कर्तुं न शक्यते अतः इत्यनेन यस्मात् वेद एव अग्निहोत्रादीनाम् अनित्यत्वं प्रतिपादयति इति भगवत्पादैरुक्तं किल इदं न सम्भवति पूर्वं यत् प्रकृतं तस्य खलु परामर्शः सर्वनाम्ना क्रियते अत्र अकस्मात् कथं वेदः आनीतः भगवत्पादैः इति भास्करेण आक्षेपः कृतः आसीत् तस्य आक्षेपस्य समाधानार्थं भामतीकारैः अग्रिमा पङ्क्तिः रचिता वर्तते इति सङ्गतिं स्मरन्तु अन्यथा किमर्थमिदं मध्ये आरब्धमिति न स्मर्तुं शक्येत पश्यन्तु अत्र च ब्रह्मपदेन तत्प्रमाणं वेदः उपस्थापितः भगवत्पादैः किमुक्तमस्ति यस्मात् वेद एव अग्निहोत्रादीनाम् अनित्यत्वं प्रतिपादयति सः वेदः कथमागतः पूर्वप्रकृतत्वं वर्तते वा वेदे अतः इत्यनेन पूर्वप्रकृतस्य खलु परामर्शः कर्तव्यः इति भास्करेण उक्तमासीत् भामतीकाराः समाधानं वदन्ति सूत्रं कीदृशं वर्तते अथातो ब्रह्मजिज्ञासा इति सूत्रं वर्तते ब्रह्म इति पदं वर्तते ब्रह्मपदं श्रुत्वा तस्य अर्थप्रतीतिः भवति इदानीम् एकसम्बन्धिज्ञानम् अपरसम्बन्धिस्मारकम् इति रीत्या ब्रह्म इति श्रुत्वा तत्प्रमाणस्य वेदस्य उपस्थितिर्भवति समग्रोऽपि वेदः अत्र न उपयुज्यते इति कृत्वा यस्य वेदभागस्य अत्र उपयोगः अस्ति अत्र प्रकृते उपयोगः अस्ति योग्यता अस्ति अन्वेतुं सः वेदभागः अत्र परामर्शितुं शक्यते परामर्शितुं शक्यते इति समाधानार्थम् इयं पङ्क्तिरस्ति भास्करस्य यत् भाष्यकाराणां भगवत्पादानुपरि दूषणाभिधानम् आसीत् तस्य उत्तरम् अनया पङ्क्त्या उच्यते अत्र च ब्रह्मपदेन तत्प्रमाणं वेदः उपस्थापितः स च योग्यत्वात् तद्यथेह कर्मचितः इत्यादिः अतः इति सर्वनाम्ना परामृश्य हेतुपञ्चम्या निर्दिश्यते अतः कोऽपि दोषो नास्ति अप्रकृतं किञ्चिदुच्यते इति न ब्रह्मपदं श्रुत्वा एकसम्बन्धिज्ञानम् अपरसम्बन्धिनः स्मारकम् इति रीत्या ब्रह्मप्रमाणं वेदः
उपस्थापितः वर्तते अतः उपस्थितस्यैव परामर्शः कृतः अत्यन्तं किमपि अनुपस्थितमेव प्रकृते आनीतं भगवत्पादैः इति नैव चिन्तनीयम् इति जातम् इतः परं किमित्युक्ते कर्मचितः लोकः क्षीयते एवमेव पुण्यचितः अपि लोकः क्षीयते इति उच्यताम् किन्तु यथा मया पूर्वम् उक्तम् अस्मिन् अशक्य परिहार दुःखं यद्वर्तते तादृश दुःख संपृक्ते सुखे वैराग्यं न भवेत् कदा यदि नित्यं सुखं किञ्चित् अन्यं नैव स्यात् यदि नित्यं सुखं किमपि न स्यात् तर्हि इदमेव सुखं तर्हि भवतु किमर्थं ततः वैराग्यम् इति स्यात् अतः भगवत्पादाः दर्शयन्ति नित्यं सुखं ब्रह्मरूपं वर्तते तर्हि इदं यो जानाति तस्य तु अनित्यसुखाद् वैराग्यं भवितुम् अर्हति इति बोधयितुम् अग्रिमा पङ्क्तिः स्यादेतत् यथा स्वर्गादेः कृतकस्य सुखस्य दुःखानुषङ्गः तथा ब्रह्मणोऽपि इत्यत आह तथा ब्रह्मविज्ञानादपि परं पुरुषार्थं दर्शयति ब्रह्मविदात्मोति परम् इति पश्यन्तु स्वर्गाक्षं यत् सुखं तत्तु कृतकं जन्यं सुखं वर्तते तस्य दुःखानुषङ्गः वर्तते किन्तु ब्रह्मरूपं यत् सुखं वर्तते तत्तु नित्यं वर्तते परमपुरुषार्थरूपं वर्तते तत् तस्य क्षयितालक्षणं दुःखं तेन सह संपृक्तं नास्ति इति आशयः तेन अयम् अर्थः तेन हेतुना अयम् अर्थः पर्यवसितः साक्षात् अतः इत्यस्य पर्यवसानं उच्यते अतः स्वर्गादीनां क्षयिता प्रतिपादकात् ब्रह्मज्ञानस्य च परमपुरुषार्थता प्रतिपादकात् आगमात् अतः शब्दस्य कः अर्थः एतावान् अर्थः स्वर्गादीनां क्षयिता प्रतिपादकात् आगमात् ब्रह्मज्ञानस्य च परमपुरुषार्थता प्रतिपादकात् आगमात् यथोक्तसाधनसम्पत् ततश्च जिज्ञासा इति सिद्धं भवति एवं रूपेण अतः शब्दस्य अर्थः भाष्यकारैः यः निरूपितः तदीयं धामती व्याख्यानं समाप्तम् इतः परं तृतीयं पदं वर्तते ब्रह्मजिज्ञासा इति आदौ प्राचीनैः मृत्तिकारैः ब्रह्मजिज्ञासा इत्यत्र कीदृशः समासः उक्तः अस्ति तत् किञ्चित् आलोचनीयं ब्रह्मजिज्ञासा इति समस्तं पदम् वृत्तिकारैः प्राचीनैः प्राचीनैः इति मया किमर्थम् उच्यते इत्युक्ते अर्वाचीनाः अपि वृत्तिकाराः केचन भाष्यकारम् अनुसरन्ति ते वृत्तिकारास्तु अत्र अन्यादृशमेव समासं वदेयुः किन्तु प्राचीनाः भगवत्पादानाम् अपेक्षया ये प्राचीनाः सन्ति तैः वृत्तिकारैः एतादृशस्थले ब्रह्मजिज्ञासा इत्यत्र ब्रह्मणे जिज्ञासा ब्रह्मजिज्ञासा इति चतुर्थी तत्पुरुषसमासः प्रदर्शितः ब्रह्मणे जिज्ञासा इत्युक्ते ब्रह्मरूप आनन्दार्थं जिज्ञासा जिज्ञासायाः ब्रह्मरूप आनन्दार्थत्वं ज्ञायेत इति कृत्वा तादृशः समासः तैः प्रदर्शितः वर्तते ब्रह्मणे जिज्ञासा इति समासस्तैः प्रदर्शितः किन्तु एतादृशं विग्रहकथनं व्याकरणानुसारि नास्ति इति कृत्वा भगवत्पादैस्तत्र चतुर्थी समासो न भवति किन्तु षष्ठी समासः एव अत्र भवेत् इति तत्र उच्यते इति स्थितिः मूले पङ्क्तिः वर्तते ब्रह्मणो जिज्ञासा ब्रह्मजिज्ञासा इदं विग्रहप्रदर्शकं वचनं ब्रह्मणः इति षष्ठी विभक्तिः वर्तते तर्हि अनेन किम् अवगन्तुं शक्यते चतुर्थी समासः नैव स्वीकर्तव्यः इति अवगन्तुं शक्यते पश्यन्तु अयमेव अभिप्रायः अस्ति काचित् वैयाकरणानां प्रक्रिया अद्य आगच्छति यावदहं जानामि तावत्पर्यन्तं वदामि अन्यत् किमपि प्रश्नादिकम् अवशिष्यते चेत् अनन्तरम् आलोचयितुं शक्नुमः पश्यन्तु षष्ठीसमासप्रदर्शन क्षणम् एकां पङ्क्तिं त्यक्तवान् अहं ब्रह्मजिज्ञासा पदव्याख्यानमाह ब्रह्मणः इति षष्ठीसमासप्रदर्शनेन प्राचां वृत्तिकृतां ब्रह्मणे जिज्ञासा ब्रह्मजिज्ञासा इति चतुर्थी समासः परास्तो वेदितव्यः यतः भगवत्पादैः ब्रह्मणः जिज्ञासा ब्रह्मजिज्ञासा इति विग्रहप्रदर्शनं कृतम् अतः प्राचां वृत्तिकृतां मतं परास्तम् इति भवद्भिः ज्ञातव्यम् कुतः इत्युक्ते पश्यन्तु ब्रह्मणे जिज्ञासा ब्रह्मजिज्ञासा इति समासो भवेत् चेत्
केन सूत्रेण भवति इत्युक्ते तत्र चतुर्थी समासः कुत्र भवति इति एकं सूत्रं वर्तते चतुर्थी तदर्थ अर्थ बलि हित सुख रक्षितैः इति सूत्रेण समासः वक्तव्यः अस्ति भूतेभ्यो बलिः भूतबलिः यूपाय दारु यूपदारु इत्यादि तस्मै इदं तदर्थम् इत्यादि समासाः तत्र प्रदर्शिताः सन्ति कुण्डलाय हिरण्यं कुण्डल हिरण्यं इति तद्वदेव ब्रह्मणे जिज्ञासा ब्रह्मार्था इयं जिज्ञासा ब्रह्मप्राप्त्यर्था ब्रह्म इत्युक्ते आनन्दरूपं तदर्थं तत्प्रयोजनमुद्दिश्य या जिज्ञासा सा ब्रह्मणे जिज्ञासा इति वृत्तिकारैः तत्र विग्रहः प्रदर्शितः किन्तु किं जातमस्ति इत्युक्ते तादर्थ्ये चतुर्थी समासः कुत्र भवेत् इत्युक्ते वैयाकरणैस्तत्र नियमः कृतः ययोः प्रकृतिविकृतिभावः वर्तते तत्रैव चतुर्थी समासः भवेत् ययोः प्रकृतिविकृतिभावः इत्युक्ते एकम् उपादानकारणम् एकं तस्य उपादेयं कार्यम् एतादृशः उपादानोपादेयभावः यत्र वर्तते तत्रैव चतुर्थी समासः वक्तव्यः इति वैयाकरणैः तत्र उक्तम् उदाहरणं किम् इत्युक्ते कुण्डलाय हिरण्यं कुण्डलहिरण्यं यूपाय दारु यूपदारु ब्रह्मणे जिज्ञासा इत्यत्र किं प्रकृतिविकारभावः नास्ति एव तर्हि ब्रह्मणे जिज्ञासा इति चतुर्थी समासः कर्तुं न शक्यते इति वैयाकरणैः तत्र निर्णीतम् अस्ति तादर्थ्यसमासे प्रकृतिविकृतिग्रहणं कर्तव्यम् इति वार्तिकं वर्तते तादर्थ्यसमासे प्रकृतिविकृतिग्रहणं कर्तव्यम् अनेन किम् अवगम्यते ययोः प्रकृतिविकृतिभावः तयोरेव तत्र चतुर्थी तत्पुरुषसमासः कर्तुं शक्यते इति स्थितिः इदानीं ब्रह्मणे जिज्ञासा इति मया उच्यते चेत् किम् अनयोः ब्रह्म इत्यस्य जिज्ञासया सह किं प्रकृतिविकारभावः अस्ति वा किं ब्रह्म इति उपादानं जिज्ञासा उपादेया अथवा विपरीतमस्ति वा नास्ति तर्हि ब्रह्मणे जिज्ञासा ब्रह्मजिज्ञासा इति कथं चतुर्थी समासः कर्तुं शक्यते इत्युक्ते तत्र कैश्चिद् उक्तं तत्र वार्तिकम् अन्यदपि एकम् अस्ति यद्यपि तादर्थ्यसमासे प्रकृतिविकृतिग्रहणं कर्तव्यम् इति एकं वार्तिकं किन्तु अश्वघासः इति एकं पदमस्ति अश्वाय घासः अश्वघासः इति तत्र चतुर्थी समासः अस्ति खलु तत्र तु प्रकृतिविकारभावः तत्रापि नास्ति तथापि चतुर्थी समासः भवति तदर्थम् अन्यदेकं वार्तिकमस्ति किम् इत्युक्ते अश्वघासादीनाम् उपसङ्ख्यानम् इत्युक्ते वार्तिककारैस्तत्र उक्तं प्रकृतिविकृतिविकारभाव अभावेपि तत्र चतुर्थी समासः अस्तु इत्येतदर्थं वार्तिकेण वार्तिककारेण केनचित् वचनं कृतम् अस्ति किन्तु भाष्यकाराः महाभाष्यकाराः किं कृतवन्तः इत्युक्ते अश्वघासः इत्यत्रापि षष्ठी समासः एव भवेत् इति तैः अन्ततो गत्वा निगमनं कृतम् इत्युक्ते ययोः प्रकृतिविकृतिभावः वर्तते तयोरेव तादर्थ्यसमासः भवेत् अन्यत्र कुत्रापि तादर्थ्यसमासो नास्ति अतः अश्वघासः इत्यत्रापि अश्वाय घासः इति विग्रहः न प्रदर्शनीयः किन्तु अश्वस्य घासः इत्येव विग्रहः प्रदर्शनीयः इदं सर्वं मनसि निधाय भगवत्पादैः किं क्रियते इत्युक्ते ब्रह्मणे जिज्ञासा इति व्याकरणदृष्ट्या शुद्धं न भवति अतः ब्रह्मणः जिज्ञासा इत्येव षष्ठी तत्पुरुषसमासः प्रकृते अपेक्षितः इति मया यावत् ज्ञायते तावद् उपपादितम् इतः परं पङ्क्तिशः अस्य अर्थः अस्माभिः ज्ञातव्यः वर्तते पश्यामः ब्रह्मजिज्ञासा पदव्याख्यानमाह ब्रह्मणः इति षष्ठीसमासप्रदर्शनेन प्राचां वृत्तिकृतां ब्रह्मणे जिज्ञासा ब्रह्मजिज्ञासा इति चतुर्थीसमासः परास्तो वेदितव्यः तादर्थ्यसमासे प्रकृतिविकृतिग्रहणं कर्तव्यम् इति कात्यायनीयवचनेन यूपदार्पादिष्वेव प्रकृतिविकारभूतेषु चतुर्थीसमासनियमात् कात्यायनेन वार्तिककारेण नियमः कृतः वर्तते चतुर्थीसमासनियमः कृतः प्रकृतिविकारभूतेषु एव तादर्थ्यचतुर्थीसमासः उदाहरणं यूपाय दारु यूपदारु एतादृशस्थले एव चतुर्थीसमासो भवेत् ब्रह्मणे जिज्ञासा ब्रह्मजिज्ञासा इति न भवेत् एतदुपरि प्रश्नः अश्वघासः इति कथं तत्र तु प्रकृतिविकारभावो नास्ति तथापि अश्वाय घासः इति कृतं खलु इत्युक्ते तत्रापि चतुर्थीसमासो नास्ति
किन्तु षष्ठी समासः एव इति अन्ततो गत्वा महाभाष्यकारैः निर्णीतं वर्तते। भवन्तः जानीयुः उत्तरोत्तरमुनीनां प्रामाण्यं, यद्यपि वार्तिककारैः किञ्चिदुक्तम् अश्वघासादीनाम् उपसंख्यानम् इति, तथापि उत्तरेण मुनिना पतञ्जलिना महर्षिणा किमुक्तम्, अश्वघासादयः षष्ठी समासाः भवन्ति, तत्रापि चतुर्थी मास्तु इति अन्ततो गत्वा प्रतिविधानं कृतम् अस्ति। तदनुसारेण किम् अन्ततो गत्वा निश्चीयते, प्रकृति विकार भावः ययोः वर्तते, तत्रैव चतुर्थी समासः वक्तुं शक्यते, अन्यथा न। तर्हि ब्रह्मणे जिज्ञासा ब्रह्मजिज्ञासा इति नैव वक्तव्यम् इति आशयः। अप्रकृति विकार भूते इत्येवमादौ तन्निषेधात्, तन्निषेधः चतुर्थी समास निषेधो वर्तते। कुत्र अप्रकृति विकार भूते इत्येवमादौ इत्युक्ते ब्रह्मजिज्ञासा इत्यादौ अथवा अश्वघासः इत्यादौ, अश्वघासादयः षष्ठी समासा भविष्यन्ति इति अश्वघासादिषु षष्ठी समास प्रतिविधानात् इति जातम्। इदानीम् अग्रिमा पङ्क्तिः या वर्तते तत्र अस्माभिः सङ्गतिः ज्ञातव्या। वृत्तिकारेण प्राचीनेन किमर्थं चतुर्थी समासः उक्तः आसीत् इत्युक्ते तस्य मनसि एवमासीत् ब्रह्मणे जिज्ञासा इत्युक्ते जिज्ञासायाः ब्रह्मार्थत्वं ज्ञातुं शक्यते, तर्हि ब्रह्मणः प्राधान्यं बोधयितुं शक्यते। एतदभिप्रायेण तेन उक्तमासीत् ब्रह्मणे जिज्ञासा, ब्रह्मार्था इयं जिज्ञासा इति। षष्ठी समासः स्वीक्रियते चेत् तत्र ब्रह्मणः जिज्ञासा, ब्रह्मजिज्ञासा इति उच्यते चेत् ब्रह्म विशेषणत्वेन खलु उपस्थितं भवति, तर्हि तद्गौणं भवति, तस्य प्राधान्यं न अवगन्तुं शक्यते। यथा अस्माभिः पूर्वं दृष्टं राज्ञः पुरुषः राजपुरुषः इति षष्ठी तत्पुरुषसमासः वर्तते, तत्र राज्ञः प्राधान्यं वर्तते वा? राजपुरुषमानय इत्युक्ते शब्दतः प्राधान्यं कस्य इत्युक्ते पुरुषस्य, राजा न आनीयते किन्तु पुरुषः आनीयते, यतोहि स एव प्रधानः, स एव विशेष्यतया उपस्थितो भवति, राजा तु विशेषणत्वेन उपस्थितः इति कृत्वा तस्य गौणत्वं वर्तते। तर्हि ब्रह्मणः जिज्ञासा इत्युक्ते, ब्रह्मजिज्ञासा इत्युक्ते ब्रह्म विशेषणतया उपस्थितं भवति, तस्य गौणत्वं स्यात् इति तेषां प्राचीनानां मनसि आसीत्। अतः ब्रह्मार्था जिज्ञासा इत्युक्ते ब्रह्मणः फलत्वं प्रतीयते, प्रयोजनत्वं प्रतीयते, प्राधान्यं वक्तुं शक्यते इति आशयेन तैः चतुर्थी समासः उक्तः आसीत्। किन्तु अत्र ब्रह्मणः जिज्ञासा इति व्याकरणदृष्ट्या शुद्धः विग्रहः वर्तते, तत्रापि शब्दतः ब्रह्म प्रधानं न चेदपि अर्थतः तस्य प्राधान्यं वर्तते एव किल इति पूर्वोक्तम् अस्माभिः स्मर्तव्यम्। वस्तुतः प्राधान्यं ब्रह्मणः, शब्दतः प्राधान्यं जिज्ञासायाः इति स्थितिः। तदेव उच्यते षष्ठी समासे अपि च ब्रह्मणः वास्तवप्राधान्योपपत्तेः इति। इतः परं किमस्ति? ब्रह्म च वक्ष्यमाणलक्षणं जन्माद्यस्य यतः इति भाष्ये पङ्क्तिरस्ति। तस्याः पङ्क्तेः व्याख्यानार्थं काचित् पातनिका भामतीकारैः उच्यते। अत्यन्तं सरलः विषयः, ब्रह्मजिज्ञासा ब्रह्मणः जिज्ञासा ब्रह्मजिज्ञासा इति सम्यक् व्याकरणदृष्ट्या शुद्धं रूपं भवद्भिः साधितं, किन्तु ब्रह्मपदस्य कः अर्थः? ब्रह्मपदस्य बहवः अर्थाः कोशादौ प्रसिद्धाः सन्ति। वेदस्तत्त्वं तपो ब्रह्म ब्रह्मा विप्रः प्रजापतिः इति अमरकोशकारैरुक्तम् अस्ति। तर्हि बहवः अर्थाः सन्ति। प्रकृते कस्य ब्रह्मणः जिज्ञासा इति प्रश्नः अस्ति इति किञ्चित् सङ्गतिं वदन्ति ते। पश्यामः, स्यादेतत् ब्रह्मणः जिज्ञासा इत्युक्ते तत्र अनेकार्थत्वात् ब्रह्मशब्दस्य संशयः, ब्रह्मशब्दस्य अनेकार्थत्वं वर्तते, अनेके अर्थाः यस्य शब्दस्य ब्रह्मशब्दस्य, सः ब्रह्मशब्दः अनेकार्थः, ब्रह्मशब्दस्य अनेकार्थत्वं वर्तते, अतः अस्माकं संशयो भवति कस्य ब्रह्मणः इयं जिज्ञासा, भोः अनेकार्थत्वं वर्तते इत्युक्ते कुत्र वर्तते इत्युक्ते भामतीकाराः स्थलानि प्रदर्शयन्ति। अस्ति ब्रह्मशब्दः विप्रत्वजातौ, ब्राह्मणे अपि ब्रह्मशब्दः अस्ति। कुत्र दृष्टः? ब्रह्महत्या इत्यादौ ब्रह्मपदस्य ब्राह्मणत्वजातिमान् इति अर्थः अस्ति। अस्ति ब्रह्मशब्दः विप्रत्वजातौ यथा ब्रह्महत्या इति, अस्ति च वेदे यथा ब्रह्मोज्झम्, ब्रह्मोज्झम् इत्युक्ते वेदत्यागः इत्यर्थः। तर्हि वेदेऽपि ब्रह्मशब्दः अस्ति, अस्तु परमात्मनि अपि वेद ब्रह्मशब्दः अस्ति इति वदन्ति। अस्ति च परमात्मनि यथा ब्रह्मवेद ब्रह्मैव भवति, अतः अस्माकं संशयः अस्ति कस्य ब्रह्मणः इयं जिज्ञासा,
तमिमं संशयम् अपाकरोति ब्रह्मच वक्षमाण लक्षणम्। भोहो कस्य ब्रह्मणः जिज्ञासा इति तव प्रश्नः खलु। यस्य ब्रह्मणः अग्रे लक्षणम् उच्यते तस्य ब्रह्मणः जिज्ञासा। अग्रे ब्राह्मणस्य लक्षणम् उच्यते वा, वेदस्य लक्षणम् उच्यते वा, तपसः लक्षणम् उच्यते वा, हिरण्यगर्भस्य लक्षणम् उच्यते वा, परमात्मनः लक्षणम् उच्यते वा। यस्य लक्षणम् उच्यते तदीया तद्विषयिणी इयं जिज्ञासा इति निर्धारं कुरु इति उच्यते। पश्यन्तु तमिमं संशयम् अपाकरोति ब्रह्मच वक्ष्यमाणलक्षणम् इति। यतः ब्रह्मजिज्ञासां प्रतिज्ञाय तज्ज्ञापनाय परमात्मलक्षणं प्रणयति ततः अवगच्छामः परमात्मजिज्ञासा एव इयं न विप्रत्वजात्यादि जिज्ञासा इत्यर्थः। तर्हि एवं रूपेण अद्य अस्माभिः पतशब्दस्य कः अर्थः इति चिन्तितम्, ब्रह्मजिज्ञासा इत्यत्र चतुर्थी समासो वा षष्ठी समासो वा इति चिन्तितम्, ब्रह्म इति पदेन परमात्मा एव ग्राह्यः, ब्राह्मणो वा वेदो वा नैव ग्रहणम् अर्हति इति ज्ञातम्। इतः परं किम् अस्ति इत्युक्ते ब्रह्मणः इति कर्मणि षष्ठी इति पुनरपि व्याकरणविचारः कश्चिदस्ति। किं ब्रह्मणः इति कर्मणि षष्ठी उत शेषे षष्ठी इति विचारः श्वः अस्माभिः कर्तव्यः अस्ति। यदि अद्यतनपाठविषयतः अथवा अन्योपि कश्चित् संशयः स्यात् तर्हि अवश्यं पृच्छन्तु इति विनिवेद्य विरमामि। आचार्यः नमो नमः। नमस्ते। तत्र एकं स्पष्टीकरणं पृच्छामि तावदेव। भवद्भिः वसति इति वस्तु इति उक्तं नित्यानित्यवस्तु विवेके। वसति इति वस्तु तत्र भामतिग्रन्थे मया न प्राप्तं, तत् भवता स्वयम् उक्तं वा तत्र भामतिग्रन्थे वर्तते वा? भामतिग्रन्थे वर्तते, पश्यन्तु पेज् नम्बर् 71। नित्यानित्ययोः वसति इति नित्यानित्यवस्तु। मम पुस्तके तद् नास्ति अतः अहं पृच्छामि, कृपया अन्यथा मा चिन्तयन्तु। मम पुस्तके तद् नास्ति अतः भवती वसति इति वस्तु इति उक्तं खलु, तदत्र नास्ति कथं भवती उक्तमिति। पश्यन्तु आचार्याः, केवलं वसति इति वस्तु इति कुत्रापि नास्ति। नित्यानित्ययोः वसति इति नित्यानित्यवस्तु इति वर्तते। तत्र अस्माभिः विविच्य ज्ञातव्यम्, आदौ वस्तु इति शब्दः निष्पादनीयः, अनन्तरं षष्ठी समासः कर्तव्यः, सोरि सप्तमी समासः कर्तव्यः। वसति इति वस्तु, नित्यानित्ययोः वस्तु, नित्यानित्यवस्तु इति। अत्र तद् वसति इति वस्तु इति नास्ति, तदर्थं मया पृष्टम्। अस्तु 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 अस्तु। आचार्याः, अत्र अन्नविषये शिल्पी इति शब्दः अस्ति, को अर्थः तस्य? शिल्पी प्रकृते तु अतिनिपुणः इत्यस्मिन् अर्थे। निपुणः शिल्पिवरेणापि न शक्यते, अत्यन्तं निपुणश्चेदपि कर्तुं न शक्नोति, अत्यन्तं कुशलः चेदपि कर्तुं न शक्नोति इति अभिप्रायः। किन्तु सामान्यरीत्या शिल्पिशब्दस्य वयं शिल्पक कला तादृशकर्ता एव, किन्तु तस्य अन्नविषये का प्रसक्तिः इति चिन्तितवान्। निपुणोपि इति अर्थः। आचार्यः, इतोपि एका शङ्का वर्तते। वस्तुतः अपाम सोमम् अमृतं पिबामः इति श्रुतिवचनं, तत्र आभूतसम्प्लवम् इति पुराणवचनम्, अतः उभयोः मध्ये कथं बलवत्त्वं भवति पुराणवचनस्य? एवं समीचीनः प्रश्नः अस्ति। पश्यन्तु आचार्याः, श्रुतिवचनपुराणवचनयोः बलाबलविचारः प्रकृते नास्ति, प्रकृते श्रुत्योः एव बलाबलविचारः वर्तते। कयोः श्रुत्योः इत्युक्ते अपामसोमम् अमृता अभूम इति आमुष्मिकसुखस्य नित्यत्वप्रतिपादिका श्रुतिः। तद्यथेह कर्मचितो लोकः क्षीयते एवमेव अमुत्र पुण्यचितो लोकः क्षीयते इति आमुष्मिकस्य लोकस्य क्षयं प्रतिपादयति अपरा श्रुतिः। अनयोः श्रुत्योः बलाबलं चिन्तनीयमस्ति। अत्र मीमांसकैः किमुक्तम्? न्यायसहकृतश्रुतिः प्रबला। तर्हि प्रकृते न्यायः कः? यत् कृतकं तत् अनित्यम् इति न्यायः। अयं न्यायः कस्याः श्रुतेः उपकारं करोति?
तद्यथेह कर्मचितो लोकः क्षीयते एवमेव अमुत्र पुण्यचितो लोकः क्षीयते इति श्रुतेः उपतारं करोति। एतादृशन्यायोपबृंहितश्रुतिः प्रबला। इदानीं किं जातम् इत्युक्ते प्रबलेन प्रमाणेन दुर्बलस्य बाधः कर्तव्यः। इदानीम् अत्यन्तबाधः कर्तुं न शक्यते खलु। अपाम सोमम् अमृता अभूम इत्यपि श्रुतिः, तस्याः श्रुतेः अत्यन्तम् अप्रामाण्यं वक्तुं न शक्यते। तर्हि किं कर्तुं शक्यते? सङ्कोचः कर्तव्यः इति। जघन्यवृत्तिः स्वीकर्तव्या, लक्षणां गौणीं वृत्तिं वा स्वीकृत्य अन्यार्थः वक्तव्यः। तर्हि अमृतत्वम् इति उक्तं किल, तर्हि विष्णुपुराणे अमृतत्वं नाम किम् इति उक्तमस्ति? आभूतसम्प्लवं स्थानं, प्रलयपर्यन्तं तत् तिष्ठति इति स्वीकर्तुं शक्यते। ओ, तस्य गौणवृत्ति गौणीवृत्तिनिमित्तं पुराणवचनं स्वीकृतं। पुराणवचनमेव श्रुत्यपेक्षया प्रबलम् इति नास्ति। नारायण, हा समीचीनम्, अवगतं, धन्यवादः। अन्यः कोऽपि प्रश्नः अस्ति वा? आचार्य, न च बोध्यस्य बोध्यनिष्ठत्वात् तदपेक्षितत्वात् इति काचित् पङ्क्तिः, तस्याः अर्थः अपेक्षितः अस्ति। कुत्र अस्ति? यथा अक्षार्थेति इति भाष्यपङ्क्तेः समीपे। हा हा हा, बहु प्राक् अस्ति वा? एकक्षणम्। हा पश्यन्तु, तत्र आदौ संगतिः स्मर्तव्या अस्ति। येषां वाक्यानां उपासनाविधौ तात्पर्यं वर्तते, तेषां वाक्यानां उपास्यस्वरूपबोधने तात्पर्यं न भवति। भवत्यः जानीयुः, एकस्य वाक्यस्य एकत्रैव तात्पर्यं स्वीकर्तव्यं भामतीकाराणां रीत्या। अवान्तरतात्पर्यम् अन्यत्र अस्ति इति वक्तुं न शक्यते इति स्थितिः। तर्हि उभयत्र तात्पर्यं स्वीक्रियते चेत् वाक्यभेदो भवति, अतः एकत्रैव तात्पर्यम् इति चिन्तनीयम्। आत्मज्ञानविधिपरेषु वेदान्तेषु न आत्मतत्त्वविनिश्चयः शाब्दः स्यात् इत्युक्ते, यदि वेदान्तानाम् आत्मज्ञानविधिपरत्वं स्वीक्रियते इत्युक्ते आत्मज्ञानपदेन अत्र उपासनारूपं ज्ञानं स्वीकर्तव्यम् अस्ति। तर्हि उपासनाविधौ यदि वेदान्तानां तात्पर्यमस्ति, तर्हि आत्मस्वरूपमपि तेभ्यः एव वेदान्तेभ्यः सिद्ध्यति इति नैव मन्तव्यम्। तदेव अग्रे उक्तं, न हि तदा आत्मतत्त्वपरास्ते। तदा यदि तत्र तात्पर्यं नास्ति तर्हि तदा आत्मस्वरूपपराः ते न भवन्ति, किन्तु आत्मज्ञानविधिपराः ते भवन्ति। यत्परत्वं तेषां वर्तते तत् एव तस्य अर्थः वर्तते इति अग्रिमा पङ्क्तिः। यत्पराश्च ते, त एव तेषाम् अर्थः इति जातम्। इतः परं पङ्क्तिः वर्तते, भवदुक्तपङ्क्तिः, न च बोधस्य बोध्यनिष्ठत्वात् अपेक्षितत्वात् अन्यपरेभ्योऽपि बोध्यतत्त्वविनिश्चयः समारोपेणापि तदुपपत्तेः। इदानीं तात्पर्यवती श्रुतिः प्रबला इति भामतीकाराणां यत् मतं सिद्धान्तलेशसङ्ग्रहादिषु अस्माभिः पठितम् अस्ति, तत्र किम् उदाहरणमासीत् इत्युक्ते, देवताविग्रहः न सिद्ध्येत्, यतोहि देवताविग्रहं प्रतिपादयितुं वाक्यं नागतं। तदानीं तैः उक्तमासीत् तात्पर्यं विना अपि तस्य किमुच्यते सिद्धिः इष्यते अस्माभिः। तदेव अत्रापि विवक्षितमस्ति, अन्यपरेभ्योऽपि बोध्यतत्त्वनिश्चयः भवतु इत्युक्ते, बोध्यं प्रकृते आत्मस्वरूपं, तस्य बोध्यस्य बोध्यतत्त्वस्य विनिश्चयः अन्यपरेभ्यः वेदान्तवाक्येभ्यः इत्युक्ते उपासनाविधिपरेभ्यः वेदान्तवाक्येभ्यः बोध्यतत्त्वविनिश्चयः आत्मस्वरूपनिश्चयः भवतु इति प्रकृतस्थले न वक्तुं शक्यते, यतोहि समारोपेणापि उपपद्यते। पश्यन्तु, अहं ब्रह्मास्मि इति किञ्चित् श्रुतिवाक्यमस्ति इति चिन्त्यताम्।
अस्याः श्रुतेः उपासना विधौ तात्पर्यम् अस्ति इत्यपि चिन्त्यताम्। तर्हि उपासना विधिपरत्वम् अस्ति चेत् आत्मनः ब्रह्मत्वं बोधयितुम् इदं वाक्यं न शक्नोति, यतोहि यत्परत्वं वर्तते स एव तस्य अर्थः। उपासना विधौ तात्पर्यम् अस्ति चेत् आत्मस्वरूपबोधनं तेन कर्तुं न शक्यते। तर्हि तादृशस्थले एतादृशः प्रश्नः कर्तुं शक्यते वा, अन्यपरेभ्योऽपि बोध्यतत्त्वविनिश्चयः इत्युक्ते तस्य वाक्यस्य उपासना विधिपरत्वम् अस्तु किन्तु आत्मस्वरूपनिश्चयः अपि तेनैव वाक्येन भवतु इति न वक्तुं शक्यते। कुतः? तादृशस्थले समारोपेणापि वाक्यार्थः उपपादयितुं शक्यते। अहं ब्रह्म वस्तुतो नास्मि चेदपि मया आरोपः तु कर्तुं शक्यते खलु, उपासना खलु कर्तव्या अस्ति, ध्यानं खलु कर्तव्यम् अस्ति, तर्हि तद् आरोपेणापि कर्तुं शक्यते। तत्र वास्तविकत्वम् अपेक्षितं वा? सालग्रामे अयं विष्णुः इति बुद्धिः कर्तव्या इत्युक्ते एतदर्थं सालग्रामस्य विष्णुत्वम् अपेक्षितं वा? तद्वदेव आत्मनः ब्रह्मत्वं चिन्तनीयम् इत्युक्ते आत्मनि ब्रह्मत्वम् अपेक्षितं वा? न अपेक्षितम् इति स्थितिः। तत् बोधस्य बोध्यनिष्ठत्वात् अपेक्षितत्वात् इति अस्य अंशस्य अर्थं श्वः कथयिष्यामि। इतोपि तत्र टीकादिकं दृष्ट्वा वक्तव्यमस्ति। अवशिष्टस्य भागस्य अर्थः मया इदानीम् उक्तः। अनिर्वाच्या विद्याद्वितय सचिवस्य प्रभवतो विवर्तायस्यैते वियदनिलतेजो भवनयः यतश्चाभूद्विश्वं चरमचरमुच्चावचमिदं नमामस्तद्ब्रह्मा परिमितसुखज्ञानममृतम्।